श्रीगजानन स्तोत्रम्। श्रीगणेशाय नमः। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन। वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन। वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय
गुहाग्रजायते नमः। पार्वतीनन्दनायैव देवानां पालकायते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन। वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन। वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते।
सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रस्य
किमिस्तुस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रस्य किमिस्तुस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रस्य किमिस्तुस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृदमिदं स्तोत्रं
मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब वर्षोद्धारकायते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके भयश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रस्य किमस्तुस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपः शुक्रादयश्च शेषाद्यः स्तोतुं सक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्तया तौ दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृदमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् इति श्री गजानन स्तोत्रं सम्पूर्णम्।